ॐ मनोजूतिर्जुषतामाजस्य बृहस्पतिर्यजमिमन्तनो त्वरिष्ठं जज्ञगुंसमिमं दधातु विश्वे देवास इहमादयन्तामो प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्मा जह्वा इव प्रवयामुज्जिहानाः प्रभानवः शिश्रते नाकमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुंसं राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। ॐ शिखायै वषट्। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुं। ॐ विश्वतश्चक्षुरुतविश्वतो मुखो विश्वतो बाहुरुतविश्वतस्पात संबाहुभ्यां धमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषट्। ॐ मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधिर्रेहभिखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। हरिः ॐ मा गणानां त्वा गणपतिगुं प्रियाणां त्वा प्रियपतिगुं निधीनां त्वा निधिपतिगुं वसो मम आहमजानि गर्भधामा त्वमजासि गर्भधामा। गायत्री तिष्ठुप् जगति अनुष्टुप् पङ्क्त्या सह बृहत्युष्णिः ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृताः सह प्रमारिखयः सप्तदैव्याः पूर्वे खां पन्थामनुदृश्य धीरा अन्वालेभिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीखिनो जज्ञे कृण्वन्ति विदथे क्षुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे
मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु